श्रीमात्रे नमः। शिवमानसपूजस्तोत्रम्। आराधयामि मणिसन्निभम् आत्मलिङ्गं मायापुरी हृदयपङ्कजा सन्निवृष्टं श्रद्धानदी विमलचित्तजलाभिषेकैः नित्यं समाधिकुसुमैः न पुनर्भवाया रत्नैकल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरं नानारत्नविभूषितं मृगमदा मोदाङ्कितं चन्दनं जाजी चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तदा दीपं देवदयानिधे पशुपते कृत्कल्पितं गृह्यताम् सौवर्णे मणिकण्डरत्नरचिते पात्रे घृतं पायसं भक्षं पञ्चविधं पयोदधियुतं रम्भाफलं साधुतं शाकानामयुतं जलं रुचिकरं कर्पूरकण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रं चामरयोर्युगं व्यजनकञ्च आदर्शकं निर्मलं वीणाभेरिमृदङ्गकाहलकला गीतं च नृत्यं तदा साष्टाङ्गं प्रणतिः स्तुतिः बहुविधा एतत् समस्तं मया संकल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो आत्मात्वं गिरिजामतिः सहचरः प्राणशरीरं गृहं पूजाते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयो प्रदक्षिणविधिः स्तोत्राणि सर्वाङ्गिरो यत् कर्म करोमि तत्त्वदखिलं शम्भो तवाराधनम्।